हरि ओम हरणी सोसम हिरण्य चंद्रम जाति वेद मेह आव ओं काम मे आवह जातवेद लक्ष्मी अणपकाम यस् हिरण्यम विंड्यम दाम अश्वूषाण ओं अश्वूर्वामृतमाद्याम हस्तनाबोधिनी श्रि देवी उपह हु श्रीम जूषता ओं काम सो स्मृता मीरण प्रकार जलम किं तृप्ता तर्पय कि पद्म स्थिता पद्मवर्ण तम इह उपभय श्रिय चंद्रा प्रभस यशसा ज्वलती श्रिय लोकलजुष्टा उदाहर तं पद्मी शरण प्रपद्ये अलक्ष्मी मे नक्षता तं आदित्यवर्णे ओं आदिवर्णे तपस अरीजात वनस्पति तवृक्ष अथ बिल्वा तस्फला तपसा नुदंतु मयांतारा या च भाह्या अलक्ष्मी ॐ उपेतुं मां देवसखकीर्तिश्च मणदा सह प्रादुर्भूत अस्मि रात्र्यास्मिन् कीर्तिमृद्धिं ददातु मे ॐ क्षुत्पिपासलां ज्येष्ठाम् अलक्ष्मीं नाशामि अहम् अभुतिम् असमृद्धिं च सर्वां निर्णोत् मे गृहात् ॐ गण्डद्वारं दुरादर्शं निष्टपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां ताम् इह उपभे श्रियं ॐ मनस काममाकूतिं वाच अशीमहि पशूनां अन्नस्य मयि श्रीश्रेतां यशः ॐ कर्दमेन प्रजाभूतां मयि शम्भव कर्दं श्रियं वासये मे कुले मातरं पद्मालिनीं ॐ आप सृजन्तु स्निग्धानि चिक्लितवस मे गृहे नीच नीचदेवीं मातरं श्रियं वासे मे कुले ॐ आद्रां पुष्टीं पुष्टिं पिङ्गलां पद्मालिनीं चन्द्रां हिरण्म्यं लक्ष्मीं जात वेद् मेयि ॐ आद्रां यक्षणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्म्यं लक्ष्मीं जात वेज् मेय् ॐ ताममे आव जातवे दोह लक्ष्मी अनापगामिनिं यस्यां हिरण्यं प्रभूतं गाव दस्य अश्वान् अहम् ओम यशुचि प्रयत्नत्व्वा जुयात अचम् अन्वहम क्षीयं सुक्तं पंचदशं च श्रीकामं सततं जपे ओम पद्मानिनी पद्मिनी पद्मपत्रे पद्म्रिए पद्मदलायताक्षि विश्वप्रिये विश्व, विश्व मनोनुकले तत्म पद्मं मयि सन्नी पद्मानने पद्म उरु पद्माक्षि पद्म तनमे भजसि पद्माक्षि यन सूक्ष्म लभाम्यहम अश्वदाई गोदाई धनदायी महाधने धन मे जुषिता देहि सर्वकामच देश मे पुत्रपोत्र धनम धान्यं हस्तश्व दिग्रथं प्रजानं भवसि माता आयुष्मन्तं करोतु मे धनम् अग्निन्धनं वायुर्धनं सूर्योर्धनं वसु धनं मित्रो बृहस्पतु वरुणं धनमस्तु मे वैनतेयसोम पिब सोमं पिबतु रुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च न लोभो भवन्ति भवन्तीकृतपुण्यानां भक्तानां श्रीसुक्तं यप हरिवल्लवे सरोजहस्ते धलन्तरं शुकगण्यमाल्यशोभे भगवति हरिवल्लभे मनोज्ञेत्रिभुन्भूतिकरिप्रसीदमयं आयुष्यं राज्ञम् विधाक्षोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु ॐ महालक्ष्मी च विद्महे विष्णुपट्ने च धीमहि तन्नो लक्ष्मी प्रचोदयात्